సంపాదించి బిల్డింగ్ అయిపోయింది కదా రిపేర్ కటింగ్ అవసరం లేదు రిపేర్ కటింగ్ గ్రామం కృషిలో కూర్చుంటాడు సంపాదించి సార్ ఆఫీసర్ స్పెషల్ ఆఫీసర్ మీరు చాలా మంది हिरण्यारणाङ्गरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो लक्ष्मीमलगामिनीं हिरण्यारणाङ्गरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं जातवेदो लक्ष्मीमलगामिनीं यस्यां हिरण्यं विद्येयं गामश्वं वरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमपक्वये श्रीर्मा देवी रुदरा तां स्वस्मितां हिरण्यप्राजारामात्राङ्गलमते तृप्तां दर्पयन्ति पद्मे स्थितां ब्रह्मवर्णां तामियोपक्वये श्रियं चन्द्रां प्रभासां दशकान्नलन्ते श्रियं लोके देवजुष्टां दहरां तां पद्मिनीमें शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो निदातो वनस्पतिस्तवृक्षोधबिल्वः तस्य फलानि तपसा नदन्तवायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमा देवसखकीर्तिश्च मणिना सह प्रातरो भोदास्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् ॐ ये मा विश्वा भुवनानि रुक्वा त्रिशरो भोदानि दधादाविदानः स आशिषाद्रविणमिच्छमाण परमच्छदो वर आविवेश विश्वकर्मा मनसा यद्विहाय धाता विधाता परमोधसन्द्रुगो तेषामिष्ठानि शमशामदन्ति यत्र पूर्वे साध्य हरिः ओं ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवम् हरिः ओं सहस्रवीरुषा पुरुषः सहस्राक्षः सहस्रवान् स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनादिरोहति एतावानस्य महिमा अदोऽध्यायाश्च पूरुषः पादोऽस्येह भवात् पुनः तदो विश्वं विक्रामदो शासनानशने अभि